यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते। यस्त्वात्मरतिरेव स्यात् यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते। तस्य कार्यं न विद्यते। यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते। आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते। यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य ಕಾರ್ಯಂ ನ ವಿದ್ಯತೆ. ಶ್ಲೋಕಾರ್ಥ. ಆತ್ಮನಲ್ಲಿಯೇ ರಮಿಸುತ್ತಿರುವವನು, ಆತ್ಮನಲ್ಲಿಯೇ ತೃಪ್ತನಾಗಿರುವವನು, ಆತ್ಮನಲ್ಲಿಯೇ ಸಮಾಧಾನ ಹೊಂದಿರುವವನು ಮಾಡಬೇಕಾದ ಕಾರ್ಯವು ಯಾವುದೇ ಇಲ್ಲ.